सर्वेभ्यो नमो नमः। अद्य वयं धर्मराजस्य वचनमेकं स्मरामः। किं तत्? त्यज दुर्जनसंसर्गं भज साधुसमागमं कुरु पुण्यम् अहोरात्रं स्मर नित्यम् अनित्यताम्। अर्थात् कथम् अस्माभिः जीवनं यापनीयम् इति चेत् धर्मराजेन उक्तं दुर्जनसंसर्गं त्यज। दुर्जनैः सह सङ्गः कदापि न कार्यः। यदि क्रियते तथापि सम्यक् जीवनयापनाय त्यजतु। अथ च भज साधुसमागमं, साधूनां सङ्गमं कुरु, तत्रैव मनः स्थापयतु। कुरु पुण्यम् अहोरात्रम्, अहोरात्रं दिनम् अथ च रात्रं सर्वदा पुण्यकरणाय मनः स्थापयतु। स्मर नित्यम् अनित्यताम्, नित्यम् एतस्य संसारस्य अनित्यतामेव स्मर। अस्मिन् संसारे किमपि नित्यं नास्तीति स्मरणं कुर्वन् जीवनं यापय।